विस्ताराय ममानं दशभिरूपगतो योजनानां सहस्रैः चक्रे पञ्चारनाभित्रिदयवति लसन्नेमिषट्की निवष्टः सप्तच्छन्दस्तुरङ्गाहितवहनधुरो हायनां शत्रिवर्ग व्यक्ता क्लुप्ताखिलाङ्गस्फुरतु मम पुरस्यन्तनश्चण्डभानो आदित्यैरप्सरूभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वालखिल्यै परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन्मणिरिवनभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्तोर्कबिम्बान् निखिलजनिभृता हार्दनाडी प्रविष्टाः नाड्यो वस्वादिबृन्दारकगण मधुनस्तस्य नानादिगुत्था वर्षन्तस्तोयमुष्णं तुहिनमपि जलान्याबिबन्धः समन्ता पित्रादीनां स्वधौषध्यमृत रसकृतो भ्रान्तिक्रान्ति प्ररोहा श्रेष्ठास्तेषां सहस्रे त्रिदिव वसुधयो पञ्चदिव्याप्तिभाजा शुभ्रांशुं तारकौघं शशितनयमुखान् पञ्चचोद्भासयन्तः आरोगो भ्राजमुख्यास्त्रिभुवनदहने सप्तसूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादा क्षिपन्तु आदित्यानाश्रिता षण्णवति गुणसहस्रान्विता रश्मयोन्ये मासे मासे विभक्तास्त्रिभुवन भवनं पावयन्तः स्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतय जनमुखा सक्रिया न क्रियन्ते आदित्यं मण्डलान्तस्फुरत् अरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनाद्यजुसामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथि ज्ञानिनामुत्तरस्मिन् साक्षात् ब्रह्मोच्युपास्यं सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सर्जनादिर्जगत्या आदित्यानामशेषप्रभवति नियतस्व स्वमासाधिकारः यत्प्राधान्यं यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वस्त्री गन्धर्वयक्षा मुनिवरभुजगा यादुधानाश्च नित्यं नृत्यैर्गीतैरभीषुग्रहनुदि महनैरग्रतस्येवया च यस्य प्रीतिं वितन्वन्त्यमिद परिकरा द्वादश द्वादशैते हृद्याभिर्वालखिल्या सरणिभणितिभिस्तम् भजे लोकबन्धुम् ब्रह्माण्डीयस्य जन्मोदितमुषसि परब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदुश्चरणपदजुषा व्याहृदीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहम् अभिधं नित्यमादित्यरूपम् भूतानां भूनभस्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः
स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं रक्सामोद्गानगेष्टं निरदिशयलस्सलोककामेशभावं सर्वावद्योदितवादुदितसमुदितं ब्रह्मशंभुं प्रपद्ये। ओमित्युद्गीतभक्तेरवयवपदवीं प्राप्तवत्यक्षरेऽस्मिन् यस्योपास्ति समस्तं दुरितमपनयद्वर्कबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघम् अखिलमपि घ्नन्ति क्रच्छव्रतानि। ध्यातः सर्वोपतापान् हरतु परशिव सोऽयमाद्योऽभिषङ्नः। आदित्ये मण्डलार्चि पुरुषविभिदयाद्यन्त मध्यागमात्मन्या गोपालांगनाभ्यो नयनपथजुषा ज्योतिषा दीप्यमानं गायत्री मंत्रसेव्यं निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशं उमावल्लभं संश्रयामि। अभ्राकल्पशतांगस्थिरफणितिमयं मंडलं रश्मिभेदा सहस्रास्तेषु सप्तश्रुतिभिरभिहिता किञ्चिदूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु दिनमणेरादिदेवस्य तिस्रः क्लुप्ता तत्तत्प्रभावप्रकटनमहिता स्नग्धरा द्वादशैताः। दुःस्वप्नं दुर्निमित्तं दुरितमखिलं अप्यामयानप्यसाध्या दोषान् दुस्थानः संस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमभ्येति चान्ति। संकीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं पत्युरह्ना। इति श्रीमदप्पय्य दीक्षित विरचितं श्रीमदादित्य स्तोत्ररत्नं संपूर्णम्।